चामुण्डेश्वरी मङ्गलस्तोत्रम् श्रीशैलराजतनये चण्डमुण्ड निषूदिनि मृगेन्द्रवाहने तुभ्यं चामुण्डायै सुमङ्गलम्। पञ्चविंशतिसालाढ्य श्रीचक्रपुरनिवासिनि बिन्दुपीठस्थिते तुभ्यं चामुण्डायै सुमङ्गलम्। राजराजेश्वरी श्रीमत्कामेश्वर कुटुम्बिनि युगनाथतते तुभ्यं चामुण्डायै सुमङ्गलम्। महाकाली महालक्ष्मी महावाणी मनोन्मणि योगनिद्रात्मके तुभ्यं चामुण्डायै सुमङ्गलम्। मन्त्रिणि दण्डिनि मुख्ययोगिनि गणसेविते बण्डदैत्यहरे तुभ्यं चामुण्डायै सुमङ्गलम्। निशुम्भमहिषाशुम्भे रक्तबीजादिमर्दिनि महामाये शिवे तुभ्यं चामुण्डायै सुमङ्गलम्। कालरात्रि महादुर्गे नारायण सहोदरी विद्याद्रिवासिनि तुभ्यं चामुण्डायै सुमङ्गलम्। चन्द्रलेखा लसत्पाले श्रीमत्सिंहासनेश्वरी कामेश्वरी नमस्तुभ्यं चामुण्डायै सुमङ्गलम्। प्रपञ्चसृष्टिरक्षादि पञ्चकार्यधुरन्धरे पञ्चप्रेतासने तुभ्यं चामुण्डायै सुमङ्गलम्। मधुकैटभसंहर्त्री कदम्बवनवासिनि महेन्द्रवरदे तुभ्यं चामुण्डायै सुमङ्गलम्। निगमागमसंवेद्ये श्रीदेवी ललिताम्बिके ओड्यानपीठगते तुभ्यं चामुण्डायै सुमङ्गलम्। पुण्ड्रेक्षुकण्डकोदण्डपुष्पकण्ठलसत्करे सदाशिवकले तुभ्यं चामुण्डायै सुमङ्गलम्। कामेशभक्तमाङ्गल्य श्रीमन्त्रिपुरसुन्दरी सूर्याग्नीन्द्र त्रिनेत्रायै चामुण्डायै सुमङ्गलम्। चिदग्निकुण्डसम्भूते मूलप्रकृतिरूपिणि कन्दर्पदीपके तुभ्यं चामुण्डायै सुमङ्गलम्। महापद्माटवीमध्ये सदानन्दविहारिणि पशाङ्कुशधरे तुभ्यं चामुण्डायै सुमङ्गलम्। सर्वदोषप्रशमने सर्वसौभाग्यदायिनि सर्वसिद्धिप्रदे तुभ्यं चामुण्डायै सुमङ्गलम्। सर्वमन्त्रात्मिके प्राज्ञे सर्वयन्त्रस्वरूपिणि सर्वतन्त्रात्मिके तुभ्यं चामुण्डायै सुमङ्गलम्। सर्वप्राणिहृदावासे सर्वशक्तिस्वरूपिणि सर्वाभीष्टप्रदे तुभ्यं चामुण्डायै सुमङ्गलम्। वेदमार्तर्महाराज्ञि लक्ष्मीवाणी वसुप्रिये त्रैलोक्यवन्दिते तुभ्यं चामुण्डायै सुमङ्गलम्। ब्रह्मोपेन्द्रसुरेन्द्रादिसम्पूजितपदाम्बुजे सर्वायुधकरे तुभ्यं चामुण्डायै सुमङ्गलम्। महाविद्यासम्प्रदात्रि संवेद्यनिजवैभवे सर्वमुद्राकरे तुभ्यं चामुण्डायै सुमङ्गलम्। एकपञ्चाशते पीठे निवासात्मविलासिनि अपारमहिमे तुभ्यं चामुण्डायै सुमङ्गलम्। तेजोमयदयापूर्णे सच्चिदानन्दरूपिणि सर्ववर्णात्मिके तुभ्यं चामुण्डायै सुमङ्गलम्। हंसारूढे चतुर्वक्त्रे ब्राह्मीरूपसमन्विते धूम्नाक्षसहस्रिके तुभ्यं चामुण्डायै सुमङ्गलम्। महेश्वरी स्वरूपे पञ्चास्ये वृषभवाहने सुग्रीवपञ्चके तुभ्यं चामुण्डायै सुमङ्गलम्। मयूरवाहे षट्वक्त्रे कौमारीरूपशोभिते शक्तियुक्तकरे तुभ्यं चामुण्डायै सुमङ्गलम्। पक्षिराजसमारूढे शङ्खचक्रलसत्करे वैष्णवी सङ्गिके तुभ्यं चामुण्डायै सुमङ्गलम्। वाराहि महिषारूढे घोररूपसमन्विते दंष्ट्राभ्युदरधरे तुभ्यं चामुण्डायै सुमङ्गलम्। गजेन्द्रवाहनारूढे इन्द्राणीरूपवासुरे व्रजायुधकरे तुभ्यं चामुण्डायै सुमङ्गलम्। चतुर्भुजे सिंहवाहे जटामण्डिलमण्डिते चण्डिके सुभगे तुभ्यं चामुण्डायै सुमङ्गलम्। द्रष्टाकरालवदने सिंहवक्त्रे चतुर्भुजे नारसिंह सदा तुभ्यं चामुण्डायै सुमङ्गलम्। ज्वलजिह्नाकरालयस्ये चण्डकोपसमन्विते ज्वालामालिनि तुभ्यं चामुण्डायै सुमङ्गलम्। भृङ्गिणे दर्शितात्मीयप्रभावे परमेश्वरी नानारूपधरे तुभ्यं चामुण्डायै सुमङ्गलम्। गणेशस्कन्दजननी मातङ्गी भुवनेश्वरी भद्रकाली सदा तुभ्यं चामुण्डायै सुमङ्गलम्। अगस्त्याय हयग्रीव प्रकटीकृतवैभवे अनन्ताख्यसुते तुभ्यं चामुण्डायै सुमङ्गलम्।